ब्रह्म लोक सर्प शेषनागपुरग्मा नमोस्तु तेभ्य सुप्रीता प्रसन्ना सन्त मे सदा लोके चे सर्प वासुकी प्रमुखाश्चे नमोस्त व्यसुप्रीता प्रसन्ना मे सदा रुद्रलोक च ये सर्पस्तक्षक प्रमुख तथा व्यसुप्रीता प्रसन्ना सन्तु मे सदा खंडावस्य तथा दाहे ये च्रिता नमोस्त ते व्यसुप्रीता प्रसन्ना सदा सर्पसत्रे रक्षिताः नमोस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा मलये चैव ये सर्पाः कार्कोटप्रेमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्ना सन्तु मे सदा धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोस्तु तेभ्यः सुप्रीताः प्रसन्ना सन्तु मे सदा ये सर्पा पर्वताग्रेषु धरी सन्धिषु संस्थितः नमोऽस्तु तेभ्यः सुप्रीता प्रसन्ना सन्तु मे सदा ग्रामे वा यदि वारण्ये ये सर्पा प्रचरन्ति हि नमोऽस्तु तेभ्यः सुप्रीता प्रसन्ना सन्तु मे सदा पृथिव्यां चैवये सर्पा ये सर्पा बिलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा रसातले च ये सर्पाः अनन्ताद्याः महाविशाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्ना सन्तु मे सदा इति सर्पस्तोत्रं सम्पूर्णम्